अथ लक्ष्म्यष्टोत्तरशतनामस्तोत्रम्। देव्युवाच देवदेव महादेव त्रिकालज्ञमहेश्वरः करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतम् लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरम् पुण्यम् सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनम् श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरम् दिव्यम् गुह्याद्गुह्यतरम् परम् दुर्लभम् सर्वदेवानाम् चतुष्षष्टिकलास्पदम् पद्मादीनाम् नवानाम् च निधीनाम् नित्यदायकम् समस्तदेव संसेव्यमणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तम् शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः। ध्यानम् वन्दे पद्मकराम् प्रसन्नवदनाम् सौभाग्यताम् भाग्यताम् हस्ताभ्याम् अभयप्रदाम् मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदाम् हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्ताम् सदा शक्तिभिः सरसि जनयने सरोजहस्ते धवलतराम् शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीदमह्यम्। प्रकृतिम् विकृतिम् विद्याम् सर्वभूतहितप्रदाम् श्रद्धाम् विभूतिम् सुरभिम् नमामि परमात्मिकाम्। वाचम् पद्मालयाम् पद्माम् शुचिम् स्वाहाम् स्वधाम् सुधाम् धन्याम् हिरण्मयीम् लक्ष्मीम् नित्यपुष्टाम् विभावरीम् अदितिम् च दितिम् दीप्ताम् वसुधाम् वसुधारिणीम् नमामि कमलाम् कान्ताम् कामाक्षीम् क्रोधसम्भवाम् अनुग्रहप्रदाम् बुद्धिमनघाम् हरिवल्लभाम् अशोकाममृताम् दीप्ताम् लोकशोकविनाशिनीम् नमामि धर्मनिलयाम् करुणाम् लोकमातरम् पद्मप्रियाम् पद्महस्ताम् पद्माक्षीम् पद्मसुन्दरीम् पद्मोद्भवाम् पद्ममुखीम् पद्मनाभप्रियाम् रमाम् पद्ममालाधराम् देवीम् पद्मिनीम् पद्मगन्धिनीम् पुण्यगन्धाम् सुप्रसन्नाम् प्रसादाभिमुखीम् प्रभाम् नमामि चन्द्रवदनाम् चन्द्राम् चन्द्रसहोदरीम् चतुर्भुजाम् चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीम् पुष्टिम् शिवाम् शिवकरीम् सतीम् विमलाम् विश्वजननीम् पुष्टिम् दारिद्र्यनाशिनीम् प्रीतिपुष्करिणीम् शान्ताम् शुक्लमाल्याम्बराम् श्रियम् भास्करीम् बिल्वनिलयाम् वरारोहाम् यशस्विनीम् वसुन्धरामुदाराङ्गाम् हरिणीम् हेमवादिनीम् धनधान्यकरीम् सिद्धिम् स्त्रैणसौम्याम् शुभप्रदाम् नृपवेश्मकदानन्दाम् वरलक्ष्मीम् वसुप्रदाम् शुभाम् हिरण्यप्राकाराम् समुद्रतनयाम् जयाम् नमामि मङ्गलाम् देवीम् विष्णुपक्षस्थलस्थिताम् विष्णुपत्नीम् प्रसन्नाक्षीम् नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीम् देवीम् सर्वभद्रभवारिणीम् नवदुर्गाम् महाकालीम् ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततम् नमताम् शरण्ये त्रिकालम् योजयेद्विद्वान् षण्मासम् विजितेन्द्रियः दारिद्र्यध्वंसनम् कृत्वा सर्वमाप्नोति यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरम् शतम् येन श्रियमवाप्नोति दरिद्रः कोटिजन्मसु
भृगुवारे शतम् धीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनम् नाम स्तोत्रमम्बा परम् शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगानस्याः सायुज्यमाप्नुयात् प्रातःकाले पठेन्नित्यम् सर्वदुःखोपशान्तये पठंस्ति चिन्तयेत् देवीम् सर्वाभरणभूषिताम् इति श्रीलक्ष्म्यष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।